सर्वेभ्यः सहृदय श्रोतृभ्यः नमो नमः। साम्प्रतिके काले संस्कृतभाषायां विपुलं साहित्यं विरच्यमाणं वर्तते। शतशः काव्यप्रणेतारः कवयन्ति संस्कृते, गद्यकाराः गद्यं गुम्फन्ति। शताधिकाः दैनिक्यः मासिक्यः त्रैमासिक्यो वा पत्रपत्रिकाः संस्कृते सम्प्रति प्रकाश्यन्ते। साहित्यप्रणेतारोऽपि सन्ति, पाठकाः अपि सन्ति। ऊनविंशशतके विंशशतके विपुलं साहित्यं संस्कृतभाषया विरचितं। महान्तः कवयः प्रादुर्भूताः अनयोः शतकयोः। एवमेव एकविंशशतकेऽपि नवीनसाहित्यपरम्परा संस्कृते नवसर्जनायाः परम्परा तथैव अग्रे सरति। एकविंशशतके अभिनवसंस्कृतसर्जनायाः यो नवोन्मेषः समजनि तमधिकृत्य विमर्शं किञ्चित् करोमि। संस्कृते नवीनानि काव्यानि किमर्थं रच्यन्ते, किमर्थं नवीनं साहित्यं लेखनीयं संस्कृते, रचनीयं वा संस्कृते इति प्रश्नस्तु अज्ञानविजृम्भितः अनुत्थानोपहतोऽपि अयं प्रश्नः। यतोहि साहित्यं तु विरचितं, प्रचुरं साहित्यं विरचितं। ये तत्र कवयितारः सन्ति, सर्जकाः सन्ति, ते तु मूर्खाः न सन्ति। अतः किमर्थं तैः साहित्यं लिखितम् इति प्रश्नः नैव उत्थाप्यः। यत् साहित्यं तैः लिखितं तत् पठ्यते, आस्वाद्यते, साहित्यस्य प्रयोजनं तेन परिपूर्यते। कीदृशं तत् साहित्यं, का वा तस्य इयत्ता, किं वा तस्य माहात्म्यं, प्रभावो वा अस्मत् समाजे इत्येव प्रश्नः विचारपदवीमधिरोहति। का आवश्यकता वर्तते संस्कृते नवलेखनस्य इति तु अविचारितरमणीयः कदाचित् प्रश्नः स्यात्, न तु विचार पदवीम् अधिरोढुं क्षमः। एकविंशशतके यत् साहित्यं द्वयोः दशकयोर्विरचितम्, अयं तु वर्षः एकविंशोत्तर-द्विसहस्रतमः वर्षः वर्तते। 20 वर्षाणि अतीतानि सन्ति अस्य शतकस्य। द्वयोः शतकयोः यत् साहित्यं विरचितं तस्य सूच्यः कैश्चिद् अस्मन् मित्रैः आधुनिकसंस्कृतसाहित्यप्रणयिभिः निर्मिताः सन्ति। प्रथमं तु विदुषी नेहल पंड्या, सा 21वीं शताब्दी के सर्जनात्मक संस्कृत साहित्य की ग्रंथ सूची इति शीर्षकेण कामपि ग्रंथ सूचीं नव साहित्य सूचीं 21 शतके निर्मितस्य साहित्यस्य निर्मितवती। सा सूची अर्वाचीन संस्कृत साहित्य परिषद बड़ोदरातः 19-द्विसहस्रतमे वर्षे प्रकाशिता। अतएव 10 वर्षेषु यत् साहित्यं 21 शतके प्रथमे दशके वा यद् विरचितं तस्यैव साहित्यस्य अत्र सन्दर्भाः सन्ति। अपरा सूची एस रंगनाथ महोदयेन निर्मिता, बिब्लियोग्राफी ऑफ संस्कृत वर्क्स इन द न्यू मिलेनियम इति शीर्षकेण कविकुलगुरु कालिदास विश्वविद्यालयेन सद्य एव प्रकाशिता। तत्र विंशोत्तर-विंशशतं वर्षं यावन्ति काव्यानि नवीनं वा साहित्यं सर्जनात्मकं संस्कृते प्रकाशमायातम्। एतेषु 20 वर्षेषु तस्य सूचना गृहीता। प्रायशः 300 प्रविष्टयः तत्र सन्ति। तृतीया सूची प्रवीण पंड्यावर्येण निर्मिता। पंड्यावर्यः स्वयमेव सुधी समीक्षको वर्तते, कविर्वर्तते, अनुवादकोऽपि वर्तते। महदवदानं तस्य वर्तते समकालिकसंस्कृतसर्जनायै। तेन अद्यावधि विरचितस्य प्रायशः 21-विंशशततमवर्षं यावत् विरचितस्य साहित्यस्य सूची एका निर्मिता।
तस्यां सूच्यां 400 प्रविष्टयः सन्ति। तासु 30 प्रायाणि महाकाव्यानि सन्ति, 100 प्रायाणि विविधकाव्यानि सन्ति, काव्यसङ्कलनानि वा सन्ति, 7 गज़ल काव्यानां संग्रहाः सन्ति, 12 गीतसंग्रहाः सन्ति, 27 मौलिकाः अनुदिताः वा उपन्यासाः सन्ति, 60 प्रायाः कथासंग्रहाः सन्ति, 8 जीवनवृत्तान्ताः सन्ति, निबन्धसंग्रहाः केचन सन्ति, यात्रावृत्तान्तः त्रिचतुराः सन्ति, 24 मौलिकानि अनुदितानि वा नाटकानि सन्ति, 8 ग्रन्थाः काव्यशास्त्रसम्बद्धाः नवीनाः मौलिकग्रन्थाः सन्ति, 11 ग्रन्थाः बालसाहित्यस्य सन्ति, अन्यानि च विविधसङ्कलनानि तस्यां सूच्यां समाविष्टानि सन्ति। अनेन एतत् सुकरमनुमातुं यत् विविधेषु काव्यरूपेषु पुष्कलं वाङ्मयं नवीनं संस्कृते विरच्यते। साम्प्रतिके काले उपन्यासाः अपि विरच्यन्ते, कथानिकाः आधुनिकधिया ताः अपि विरच्यन्ते, महाकाव्यानि तु विरच्यन्ते एव, मुक्तक काव्यानि बहुधा विरच्यन्ते, बालसाहित्यमपि सम्प्रति अधिकाधिकं विरच्यते। इयं नवीना कापि प्रवृत्तिर्वर्तते। उपन्यासाः इदानीं पूर्वतने काले यावन्तो उपन्यासाः गद्यकाव्यानि वा विरचितानि आधुनिकदृष्ट्या आधुनिककथा शैल्या, ततोप्यधिकतरम् उपन्यासाः 21 शतके अस्मिन् प्रकाशं गताः। साहित्यं विरच्यते, साहित्यं प्रकाश्यते, पाठकाः सन्ति। अहं स्वकीयेन अनुभवेन जानामि, यदहं यत्किञ्चिदहं लिखामि प्रकाशम् आयाति, तस्य पाठकाः सन्ति। मदीयं महाकाव्यं एषमा एव प्रकाशितं, प्रकाशितमात्रे एव तदधिकृत्य द्वयोः विश्वविद्यालययोः शोधकार्याणि अनुसन्धानोपादये प्रवर्तितानि। पाठकाः तस्य सन्ति एव इति अहं जानामि। अत एव साहित्यं रच्यते, प्रकाश्यते, पाठकाः सन्ति इति। संस्कृतम् अतीतस्य भाषा वर्तते, नवीनं तत्र न किञ्चित् विरच्यते इति केषाञ्चित् यदि धारणा वर्तते, तर्हि भवतु सा। ते सम्यक् पोषयन्तु तां धारणां, सुखेन जीवन्तु। वयमपि सन्तुष्टाः। अस्माकं या सर्जना प्रवृत्तिर्वर्तते संस्कृते रचनया, अस्माकं रचनाशीलता तत्र प्रसरीसर्ति, तेन वयं मुदिताः स्मः। वयम् अरण्यरुदनशीलाः स्वल्पाः एव न स्मः। शतशः सहस्रशः सन्ति अस्मत् सदृशाः। अतः विचारोऽपि करणीयः। यत् कीदृशं साहित्यं विरच्यते तत्र युक्तियुक्तः विचारः करणीयः स्यात् एतस्य साहित्यस्य। यदि काश्चन न्यूनताः सन्ति तर्हि ताः विचारणीयाः। यदि उपलब्धयः तस्य साहित्यस्य सन्ति ताः अपि पुरस्कर्तव्याः, प्रस्तोतव्याः वा इति धिया किञ्चित् वच्मि। अस्य अभिनवोन्मेषस्य नवीने काले नवयुगे वा संस्कृतसाहित्यस्य यः अभिनवोन्मेषः सञ्जातः, तस्य अतिमहदेतद् वैशिष्ट्यमेकं वर्तते यद् देशस्य एकस्मिन्नेव कोणे तत् सङ्कुचितं सीमितं वा नास्ति। सा रचना प्रवृत्तिः संस्कृते कस्मिंश्चित् एकस्मिन् प्रदेशे स्यात् इति तु न। प्रत्येकं क्षेत्रे देशस्य प्रत्येकं कोणे संस्कृतस्य कवयः सन्ति। देशस्य नानानगरेभ्यः संस्कृतपत्रिकाः, समाचारपत्राणि, वृत्तपत्राणि वा प्रकाश्यन्ते। तो क्षेत्रीया भाषा नास्ति संस्कृतं। केवलं भारतस्य भाषा नास्ति, विदेशेष्वपि संस्कृते नवीनाः रचनाः लिख्यन्ते। अहं जानामि एतत् यत् नेपालदेशे बहवः संस्कृतस्य कवयः सन्ति, सम्यक् ते काव्यानि लिखन्ति। अन्येष्वपि देशेषु संस्कृते नवीनाः रचनाः भवन्ति। ये पंडिताः इतः
विदेशेषु गताः ते संस्कृतेऽपि तत्र रचनां कुर्वन्ति। तादृशान् अपि प्रबुद्धान् पंडितान् महाकवीन् सुकवीन् वा अहं जानामि, ये विदेशेषु तत्र व्यवस्थिताः सन्ति, वसन्ति स्थायीतया, किन्तु संस्कृतस्य कवयः सन्ति। अतएव संस्कृतं क्षेत्रीया भाषा नास्ति, केवलं भारतस्य भाषा नास्ति, विदेशेष्वपि तस्यां रचनाः क्रियन्ते। भारते तु भारतभुवि मण्डनायमाना सा वर्तते। अपूर्वैव सर्जनाया उन्मेषः साम्प्रतिके काले संस्कृते सञ्जायते। तत्र ज्येष्ठा वरिष्ठा बहवः रचनाकाराः स्वप्रज्ञा विवेकमहिमान्वितं काव्यं तन्वन्ति अस्मिन् काले इत्यपि वैशिष्ट्यं। प्रायशः 80-वर्षीयाः 90-वर्षीयाः एतादृशाः कवयः सन्ति अस्माकं। ते अस्माकं गौरवास्पदं सन्ति। तेषां रचनाः एकविंशशतके, तेषां नवीनाः रचनाः एकविंशशतके प्रकाशं गताः। एतादृशाः न केवलम् एको वा द्वौ वा त्रयो वा, अपि तु एतादृशाः प्रौढिप्रकर्षं समागताः वर्षीयांसः महाकवयः संस्कृते बहवः सन्ति। तेषु केषाञ्चित् नामानि, तेषां काव्यानां च विषये अहं किञ्चित् अत्र विचारं करिष्ये। अनन्तरं च प्रौढाः कवयः सन्ति, ये प्रौढिप्रकर्षं प्रकटयन्ति। आयुषा अवराः अस्मादृशाः अपि सन्ति, ये नवीनकल्पनावितानं तेनिरे समकालिके संस्कृतसाहित्ये। कनिष्ठाः अपि कवयः सन्ति, प्रायशः 20-वर्षीयाः युवानः, तेऽपि संस्कृते नवीनं साहित्यं रचयन्ति। एतादृशः प्रसारः संस्कृतसर्जनायाः साम्प्रतिके काले वर्तते। ये अत्यन्तमेव ज्येष्ठाः वरिष्ठाः कवयः, श्रेष्ठाः अपि ये सन्ति, तेषु शङ्करदेव अवतरे। इदानीं तु दिवङ्गतः, किन्तु एकविंशशतके सीतायनम् अत्यन्तं रुचिकरं काव्यम् एतस्य प्रकाशितं। नारीशतकम् इति अत्यन्तमेव मार्मिकं काव्यम् अस्य 20-शतके प्रकाशितम्। अन्यान्यपि काव्यानि अस्य 20-शतके प्रकाशितानि, किन्तु 21-शतकेऽपि अस्य रचना तथैव सातत्येन प्रचचाल, तथैव च प्रकाशं गता। गोविन्दचन्द्र पाण्डेयः अस्य अस्माकं युगस्य महाकविषु अग्रगण्यः। मुक्तकानि तेन रचितानि, महाकाव्यं तु न रचितं, किन्तु एकैकमपि मुक्तकं तस्य प्रबन्धशतायते। एतादृशानि मुक्तककाव्यानि तेन रचितानि। तस्य भागीरथी इति मुक्तककाव्यानां, तस्य काव्यानां वा संग्रहः 21-शतके एव प्रकाश्यं गतः। परमानन्दशास्त्री इदानीं सोऽपि दिवङ्गतः। एते शङ्करदेव अवतरे, गोविन्दचन्द्र पाण्डेयः, परमानन्दशास्त्री, जगन्नाथपाठकः, रामकरणशर्माणः, एते रेवाप्रसाद द्विवेदिनश्च, एते सद्यो दिवङ्गताः। अस्माकं दुर्भाग्यवशात् एते अस्मान् विहाय, एतन्मर्त्यलोकं विहाय अमरलोकं प्राप्ताः, किन्तु एते 21-शतके साहित्यं विरचयन्तः आसन्। इयं शताब्दी एतेषां कृतित्वेन धन्यतां समुपगता। एकं नाम तत्र प्रायशः विस्मर्यते, वासुदेव द्विवेदी सार्वभौमः। स तु संस्कृतस्य प्रचारे तथा संलग्नः यत् संस्कृतस्य कश्चन अयमपि कविर्वर्तते इति प्रायशः विस्मर्यते, किन्तु मार्मिकः कविर्वर्तते। तेन भारतीयजनतायाः हृदं
हृदयं स्पृशन्ति यादृशी कविता प्रणीता सा तु दुर्लभा वर्तते संस्कृते। तस्य अत्यन्तमेव सारल्यं यथा प्रकृत्या सरलः तथैव कवितापि तस्य सरला तरङ्गिणीव प्रवहति। तदीया काव्यधारा तस्य कविता अपि तथैव न केवलं सरलाः सरसाः अपि सन्ति। प्राञ्जला अभिव्यक्तिः तत्र वर्तते। तस्य अयं 4उत्तरद्विसहस्रतमे वर्षे दिवङ्गतः। अस्याः शताब्द्याः प्रथमचतुर्षु वर्षेषु असौ जीवति स्म। 4उत्तरद्विसहस्रतमे वर्षे एव तस्य महाकायः कश्चन काव्यग्रन्थः अद्यापि इति शीर्षकेण प्रकाशितः। सः ग्रन्थः समकालिकसंस्कृतसाहित्ये अत्यन्तमेव महनीयः ग्रन्थः वर्तते। एतादृशः ग्रन्थः प्रायशः अन्यः न स्यात्। तेन समग्रस्य जीवनस्य ये चिरसञ्चिताः अनुभवाः सन्ति ते सर्वे अस्मिन् ग्रन्थे गुम्फिताः सन्ति। अत्यन्तं सरलेन गद्येन तेन स्वानुभूतयः सहजं निश्चलं प्रकाशिताः। भावाभिव्यक्तिः अत्यन्तमेव परिष्कृता वर्तते, किन्तु भाषा अत्यन्तं सहजतया निस्सरति निर्गच्छति। तस्य कीदृशी दृष्टिः वर्तते। स्वकीया जीवनयात्रा तेन प्रकाशिता। आत्मकथा इयं वर्तते। तत्र निबन्धाः अपि सन्ति, यतोहि ये विचाराः तस्य मनसि उच्छलन्ति तरङ्गितायिता भवन्ति ते विचाराः तेन अस्मिन् अद्यापि इति संहितात्मके ग्रन्थे प्रकटीकृताः सन्ति। 65 पुस्तकानि वासुदेव सार्वभौमवर्येण प्रकाशितानि सन्ति। प्रायशः सर्वाण्यपि पुस्तकानि संस्कृतमाध्यमेन तेन लिखितानि। बालसाहित्यमपि प्रचुरं तेन लिखितं, किन्तु अद्यापि इति यः ग्रन्थः तस्य वर्तते स तु तेन जीवनस्य अन्तिमं दिवसं यावत् लिखित्वा पूरितः। तस्य मृत्योरनन्तरम् असौ ग्रन्थः प्रकाशं गतः। विश्वकोशात्मको अयं ग्रन्थः वर्तते। प्रायशः 500 पृष्ठेषु विस्तृतः एतादृशः ग्रन्थः वर्तते। समग्रेपि भारते अटाट्यां कुर्वाणेन अनेन महाभागेन यद्यद् दृष्टं यद्यद् अनुभूतं तत्र क्वचित् गद्येन क्वचित् पद्येन यथा रुचि यथा प्रवृत्ति तेन अभिव्यक्तिं नीतम्। अभिव्यक्तिपाटवं तु तस्य सर्वथा वर्तते। नेपालदेशे पर्वतीयेषु अञ्चलेषु असौ गतवान्। नाना जनान् मिलति, तेषां प्रकृतिः अवलोकयति, सूक्ष्मं पर्यवेक्षणम्, अत्यन्तमेव रोचकाणि संस्मरणानि तस्य सन्ति। तदीया सर्वापि रामकथा अत्र गुम्फिता वर्तते। नाना सम्मेलनेषु भागं गृहीतवान्। तत्र अत्यन्तमेव क्वचित् हास्यास्पदं घटितं भवति इत्यपि विनोदवृत्त्या असौ सहजं वर्णयति। एकस्मिन् मिथिलायां जायमाने अखिल भारतीय संस्कृत सम्मेलने मैथिलाः पंडिताः अस्माभिः मत्स्यभोजनं न प्राप्यते इति अमुं विषयमालम्ब्य तत्र कलहं कुर्वाणाः सन्ति। ते एव पंडिताः शूद्रः न अत्र भोजन निर्माता भवेत्, शूद्रः अत्र सूपकारो न स्यात् इत्यपि विषयम् आदाय ते कलहं कुर्वन्ति। एतस्य सर्वस्य रोचकं चित्रणम् अनेन तत्र कृतं। क्वचित् कस्मिंश्चित् प्रान्ते नाट्यप्रदर्शनं संस्कृतेन असौ दृष्टवान्। कादम्बरी गद्यकाव्यमाश्रित्य नाटकं तत्र प्रयोजितम्। असौ नाट्ये ये अभिनेतारः सन्ति तैः मिलितः। तेषु तादृशः कश्चन अभिनेता यः अभिनयं करोति पुण्डरीकस्य अभिनयं कारं असौ तदीये भावे तथा मग्नः यद् अत्यन्तमेव रुग्णः जातः मरणासन्नः। यथा पुण्डरीकः महाश्वेतायाः शापेन तत्र मृत्युमुपागतः तथा असौ मृत्युशय्यां
लग्नः एतादृशी स्थितिः। क्वचित् अत्यन्तं कारुणिकाः प्रसङ्गाः सन्ति, क्वचित् हास्यपूर्णाः प्रसङ्गाः सन्ति, नाना जीवनानुभवाः सन्ति। मङ्गलाचरणमपि अद्भुतं वर्तते, यस्य वासुदेव द्विवेदिनः सार्वभौमस्य अस्मिन् ग्रन्थे देवतानां वन्दना कृता मङ्गलाचरणे। 15 पृष्ठेषु विततं यद् मङ्गलाचरणं वर्तते, चम्पूशैल्यां कृतम्। ईशवन्दना वर्तते, भारतवन्दना वर्तते, अनन्तरं च गैलीलियो, सोकर्टी, सुकरात, गियार्दाने, ब्रूनो गैलीलियो, डॉन काल्विन, जॉन क्लिफ, जॉन हस इत्यादि वैदेशिकानां, दार्शनिकानां, पंडितानां, वैज्ञानिकानां वा वन्दना अनेन कृता। अनन्तरं च वेन्साङ्ग्, अल्बिरूनी, दाराशिको, मैक्स् मूलर् प्रभृतीनां महापंडितानां, एते तु महापंडिताः सन्ति इति तु न संशीति। वासुदेव द्विवेदी सार्वभौमः जानाति यद् अल्बेरूनी महापंडितः, दाराशिकोः का कथा, तस्य कीदृशं तस्य अवदानम्, अतएव तेषां वन्दना अनेन कृता। एतादृशी उदारता वर्तते। इदानीं यादृशी संकीर्णता प्रसरति अस्माकं देशे, अत्यन्तमेव शोचनीया वर्तते। ये आदरास्पदं सन्ति जनाः, तेषाम् आदरः यदि न क्रियते तर्हि तत्र अस्माकं सा कृतघ्नता वर्तते। कृतघ्नः अस्माकं समाजः शनैः शनैः जायते। संकुच्यमानं समाजः अस्माकं संकुच्यमानः जायते अस्माकं समाजः। द्विवेदी सदृशाः पारंगताः पंडिताः, पारंपरिकाः पंडिताः, ते ये आदरार्हाः जनाः सन्ति तान् आद्रियन्ते। मार्क्स् महोदयस्य, डार्विन् महोदयस्य, फ्रायड महोदयस्य, कांट महोदयस्य, गेटे महोदयस्य वन्दनां कुर्वाणेन द्विवेदीवर्येण कथितं यत् एते सर्वे ऋषयः सन्ति, एतेपि ऋषयः एव सन्ति। अनन्तरं च श्लोकमेव अहं पठामि। मम प्रियः अयं श्लोकः वर्तते। श्रमिकाणां वन्दनम् असौ करोति। वासुदेव द्विवेदी सार्वभौमः। यं घोरखातमवलोक्य खनिप्रदेशे अद्यापि भीतरदयं परिकम्पते मे। तत्रैव ते मृतिमुखे निजमर्पयित्वा शाम्यन्ति ते परमसाहसिकाः नमस्याः। ते परमसाहसिकाः श्रमिकाः नमस्याः सन्ति। ये खनिप्रदेशे, कोल माइन्स मध्ये ते दिवंगताः, तत्रैव ते भूमौ न्यग्भूताः, बहिर्निर्गन्तुं नैव पारितवन्तः। इयं दुर्घटना जाता अंगार खनि मध्ये, अत्यंतमेव गंभीरा दुर्घटना, परम कारुणिकी दुर्घटना या संजाता। तां दुर्घटनां स्मरन् तान् श्रमिकान् असौ नमो वाकं प्रशास्ति। एतादृशः अयम् अन्यादृश एव अयं साहित्यकारः संस्कृतस्य वर्तते। किन्तु परिणतवयस्कः प्रायशः 90 वर्षीयः अस्माकं मध्ये व्यराजत असौ। अनन्तरम् आचार्य महाप्रज्ञः, तस्यापि गणना क्वचित् आधुनिक संस्कृत साहित्यकारेषु न भवति। किन्तु विपुलं साहित्यं दीक्षायाः प्राक् मुनिनथमल इति तस्य नाम आसीत्। मुनिनथमलस्य काव्यानि सन्ति। अश्रुवीणा इति अत्यन्तमेव हृद्यं निर्वद्यं कारुणिकं करुणरससमन्वितं काव्यं तस्य वर्तते अश्रुवीणा। दीक्षानन्तरं यदा असौ जैनमुनित्वेन काञ्चन पदवीमधिरूढः, तदानीमपि संस्कृते प्रचुरं वाङ्मयं, प्रचुरं साहित्यं च तेन लिखितं। दशोत्तर-द्विसहस्रतमे वर्षे तस्य दिवङ्गमनं सञ्जातं, दिवङ्गतः असौ। अस्मिन्नेव वर्षे तस्य अन्तिमं काव्यसङ्कलनं प्रकृतिविहार इति शीर्षकेण प्रकाशितम्। अस्मिन् प्रकृतिविहारे 8 खण्डेषु 18,300 कविताः काव्यानि वा सन्ति। अयं दार्शनिकः कविः वर्तते, जैनमुनिः वर्तते।
जैन दर्शनं तस्य रक्ते प्रवहति, अतएव तस्य काव्याभिव्यक्तौ अपि तद्दर्शनं काव्यभाषया बहिरायाति, अभिव्यक्तिं याति। अतएव अयमपि अन्यादृशः कविः वर्तते। अंतर्जगत् बहिर्जगत् उभे अपि जगति अस्य काव्य संसारे, अस्य काव्य विश्वे विश्रान्ते। उदाहरणमेकं पठामि। निद्राम् अधिकृत्य किञ्चित् काव्यम् अस्य महाप्रज्ञस्य वर्तते। निद्रे दरिद्रानपि पश्य किञ्चिन् निर्वाससो ये निवसन्ति नित्यम्। किं शीतभीता धनिनोऽनुयासि न वेत्सि भीता हि जडा भवन्ति। एतदेव कथितं। सामान्यं कथनं प्रतीयते। निद्रां प्रति कथयति यत् किञ्चित् दरिद्रानपि पश्य, दरिद्रानपि अवलोकय, ये निर्वाससः नित्यं निवसन्ति, वस्त्राणि न सन्ति, नग्नाः प्रायशः सन्ति, शीतकाले अत्यन्तं शीतेन पीडिताः, ते स्वप्तुं नैव पारयन्ति, तेष्वपि दृष्टिः देया इति असौ निद्रां सम्बोधयति। इति तु पूर्वार्धं। किं शीतभीता धनिनोऽनुयासि। त्वं स्वयमेव शीतेन भीता धनिनामेव शय्यासु किमर्थम् उपसर्पसि इति असौ प्रश्नेन उट्टङ्कयति निद्रां। यद् दरिद्राः शीतपीडिताः सन्ति, त्वमपि शीतपीडिता, तेषां सकाशं न यासि, धनिनां सकाशं याति, यतोहि तेषां तूलराशिः वर्तते, कोमलाः शय्याः प्रच्छदाः सन्ति तेषाम्, अतएव तेषां शय्यासु त्वम् उपसर्पसि, त्वं शीतभीता वर्तसे, तेपि दरिद्राः शीतभीताः सन्ति। तो न वेत्सि भीता हि जडाः भवन्ति। त्वं न जानासि यदि ये भीताः सन्ति ते जडाः भवन्ति। इयमेव पङ्क्तिः वर्तते, अत्रैव स्वारस्यं वर्तते। यः भयग्रस्तः स तु मृतप्रायः, जडप्रायः, तो तमपि जडीभूता वर्तते, त्वयि तत्र जाड्यं वर्तते। तो जड शब्दे नाना अर्थाः विश्रान्ताः सन्ति, अत्रैव तस्य चिन्तनं वर्तते। तो भयेन दरिद्राः न कम्पन्ते, ते तु शैत्येन कम्पन्ते। इयं या निद्रा वर्तते सा तु भीता वर्तते, सा भीता शैत्येन भीता, सा धनिनः उपसर्पति। तो भीताः जनाः तत्र कापुरुषाः भवन्ति। ये कापुरुषाः भवन्ति ते मृतप्रायाः इति सन्देशः कवेः अत्र गूहितो वर्तते। एकम् अन्यदपि आलोकम् अधिकृत्य किञ्चित् काचन अभिव्यक्तिः तेन विहिता महाप्रज्ञेन। आलोकशून्या अपि सन्ति केचित्, आलोकभीता अपि सन्ति केचित्, आलोकमुग्धा अपि सन्ति केचित्, आलोकदक्षा विरला भवन्ति। इयं काचन नवीना पदावली गुम्फिता वर्तते। एतादृशी पदावली प्रायशः अदृष्टपूर्वा वर्तते। तो अयोनिः अयम् अर्थः, समाधिजन्यः अयम् अर्थः इत्यपि वक्तुं शक्यते। वामनस्य यः समाधिगुणः, असौ गुणः अत्र अभिव्यक्तिम् उपागतः वर्तते। तो केचन जनाः तत्र आलोकशब्दस्यैव नानार्थाः सन्ति। यमकः अलङ्कारः तत्र चतुर्धा विन्यस्तः अनेन आलोकशब्दः नानार्थततिम् अत्र गमयति। आलोकशून्या अपि सन्ति केचन जनाः आलोकशून्याः सन्ति। तो तेषां प्रज्ञालोकः न वर्तते, अन्तसि अन्धकारः तेषां वर्तते, तेषां चैतन्यं तमश्छन्नं वर्तते इत्यपि अर्थः। बहिर्जगति आलोको न वर्तते, दीपप्रकाशोऽपि तैर्न लभ्यते, अन्धकारे ते कुटीरे क्वचित् वसन्ति इत्यपि अर्थः स्यात्। आलोकशून्या अपि सन्ति केचित्, आलोकभीता अपि सन्ति केचित्। केचन जनाः आलोकेन भीताः भवन्ति। आलोको मा भूत्, यतोहि सत्यं तत्र प्रकाश्येत इति कृत्वा ते आलोकात् अपसरन्ति। एतादृशाः अपि भवन्ति। प्रागेव कथितं पूर्वस्मिन् श्लोके यत् भीताः जडाः भवन्ति। तो एतादृशाः जडाः जाड्य मान्द्यादिग्रस्ताः जनाः आलोकभीताः अपि सन्ति जगति, आलोकमुग्धाः अपि सन्ति केचित्।
कीदृशी अभिव्यक्तिः? केचन जनाः आलोकमुग्धाः भवन्ति, आलोकविषये मोग्ध्यभावं तेषु वर्तते, ते न अवगच्छन्ति यद् आलोकः कीदृशः, आलोकस्य स्वरूपं ते न जानन्ति, तेषां चेतसि आलोकः स्यात् किन्तु ते न परिचिन्वन्ति यद् आलोकस्तु मदीये अन्तसि विराजमानः वर्तते। बहिरपि आलोकः वर्तते, ते तं द्रष्टुम् अनुभवितुं न पारयन्ति, आलोकमुग्धाः ते सन्ति, मोग्ध्यवशात् ते आलोकं नैव अवजानन्ति अवगच्छन्ति इति वक्तव्यम्। आलोकदक्षाः विरलाः भवन्ति। अत्र स्वारस्यं, मुक्तककवेः किं लक्षणं? मुक्तककविः महाकविः कथं भवति? सर्वे मुक्तककवयः महाकवयो न भवन्ति, कवयन्ति, शतशो जनाः संस्कृतेपि कवयन्ति, तो द्वित्रा एव विरला मुक्तककवयः महाकवयः भवन्ति। तेषां मुक्तिकेषु एतादृशी अभिव्यक्तिर्भवति। तेषां कला कीदृशी भवति यत् चतुर्थे चरणे एव स्वारस्यं तत्र समाहितं वर्तते। सर्वं जीवनदर्शनं, सर्वोपि बोधः कवेः चतुर्थे चरणे अन्ततः अभिव्यक्तिं याति। चतुर्थस्य चरणस्य यदा स्फोटनं भवति तदैव ज्ञायते यत् किं वक्तव्यं वर्तते कवेः। तो आलोकदक्षाः विरलाः भवन्ति। तो आलोके दक्षता येषु स्यात् तादृशाः जनाः, ये आलोकम् अधिकृताः सन्ति, आलोके येषाम् अधिकारः, ते आलोकं जानन्ति, आलोकं प्रसारयितुं शक्नुवन्ति, आलोकम् अवगच्छन्ति, आलोकं बोधयितुं शक्नुवन्ति। आलोकस्यापि नानार्थाः सन्ति, ते तादृशाः जनाः विरलाः। तत्र छटा वर्तते, अर्थानां कापि विरला छटा अत्र वर्तते। एतादृशानि काव्यानि अस्य महाप्रज्ञस्य वर्तते। गोविन्दचन्द्रपाण्डेयः उत्तर-द्विसहस्रतमे वर्षे भागीरथी इति संकलनं तस्य प्रकाशितं। 7 खण्डाः अस्मिन् संकलने सन्ति। 63 मुक्तकानि काव्यानि वा अत्र सन्ति। पृथक् पृथक् काव्यानि सन्ति नाना शीर्षकेषु। 63 कविताः काव्यानि वा सन्ति। पारंपरिकः बोधः अत्यन्तमेव परिपक्वः वर्तते अस्य कवेः, महाकवेः गोविन्दचन्द्रपाण्डेयस्य। समकालिकतापि तत्र, कंटेम्पोरेनाइटी समकालिकतापि तत्र अनुस्यूता वर्तते। प्रभाववादी काव्यस्य उदाहरणमेतत्। इम्प्रेशनिस्ट पोएट्री इत्यस्य उदाहरणं तदीयं काव्यं वक्तुं शक्यते, किन्तु भारतीयः मूल्यबोधः, पुरुषार्थबोधः, दर्शनशास्त्रे यादृशं तस्य गहनं पाण्डित्यं, दर्शनं जीवति असौ। यैः असौ दृष्टः ते तु जानन्ति एव यद् असौ दार्शनिकस्तु वर्तते, किन्तु दर्शनं जीवति, अनुभूतिमयं दर्शनं तदीयं वर्तते। तो तदपि दर्शनं तस्य जीवनदर्शनमपि एतेषु काव्येषु प्रकटितम्। अन्तर्जगत् बाह्यजगति उभे अपि अत्र सम्मिलिते संगमं विदधतः। क्वचित् बहिर्जगत् अधिकतरं वर्णयति, क्वचित् तु अन्तसि आत्मानं गवेषयति, आत्मानं अवलोकयति। केवलं कश्मीरप्रदेशमधिकृत्येव 23 काव्यानि अस्मिन् भागीरथी संकलने तस्य सन्ति। का सौन्दर्यदृष्टिः, के भावाः, कीदृशं जीवनस्य अवलोकनम् इति सर्वं रमणीयम् अत्र वर्तते। साक्षी भावेन असौ अवलोकयति, जीवनस्य प्रवाहं साक्षी भूत्वा असौ अवलोकयति दार्शनिककविः। किन्तु संवेदना वर्तते, ये जनाः सन्ति तेषां जीवनव्यापारान् विलोकयति, तेषां जीवने सम्पृक्तिम् अपि याति, पुनः बहिरपि याति। तो ताटस्थ्यं तादात्म्यं च उभयमपि गोविन्दचन्द्रपाण्डेयस्य काव्ये वैशिष्ट्यं लक्ष्यते। कानिचित् उदाहरणानि अहं पठिष्यामि। यथा उक्तं, कश्मीरदेशमधिकृत्य तेन बहूनि काव्यानि लिखितानि। तो कश्मीरे दरिद्राः जनाः शीतकाले कथं मार्गेषु सञ्चरन्ति इति तेन अस्मिन् छन्दसि वर्णितम्। प्रावारान् और्णधूम्रान् ददति बहुविधान् मस्तके वेष्टनानि। सृग्धरा छन्दसि जीवनस्य प्रवाह सृग्धरावत्
तेन अवलोकितः। प्रावारान् और्णधूम्रान् ददति बहुविधान् मस्तके वेष्टनानि शीतारक्ताः कपोले स्वतनुमुपहिताः कण्डिकाः सेवमानाः हास्ये हास्यं दधाना हृदय नयनगामार्तिमावेदयन्तो भूस्वर्गेऽप्यत्र देशे प्रकृति सुषमिते हन्त दारिद्र्यदीनाः। एतत् कथितं तेन कश्मीरा भूस्वर्गः इति तु कथयन्ति सर्वे। के कथयन्ति? ये धनिनः सन्ति, ये बादशाह जनाः सन्ति, ते लिखन्ति यत् क्वचिदपि यत्र अस्मिन् लोके अस्यां धरित्र्यां स्वर्गः वर्तते तर्हि तद् अत्रैव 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 वर्तते इति ते लिखितवन्तः। यतोहि तेषां सविधे धनमासीत्। ये संघर्षं जीवनसंघर्षं कुर्वन्ति दरिद्राः सन्ति ते तु कश्मीरे भूयांसः सन्ति, तेषां वेदनां न कोऽपि अवगच्छति। कीदृशं जीवनं ते जनाः यापयन्ति। कश्मीर विषये बहु जल्पनं विधीयते, किन्तु तत्र गत्वा कवि यद् अवलोकयति तदसौ चित्रयति, तदपि विचारणीयं वर्तते। एते जनाः सन्ति प्रावारान् और्णधूम्रान् ददति बहुविधान्। ऊर्णायाः निर्मितान् प्रावारान् एते स्वशरीरे धृत्वा बहुविधान् प्रावारान्, यतोहि अत्यन्तं शैत्यं वर्तते, अतएव एकः प्रावारः न वर्तते, बहुविधान् प्रावारान् ते धारयन्ति। मस्तके वेष्टनानि, मस्तकेऽपि वेष्टनं धृतं, मस्तकेऽपि शैत्यं न स्यात् इति धिया किञ्चित् परिहितं वर्तते। शीतारक्ताः कपोले, कपोलद्वयं सर्वेषां जनानाम् आरक्तं भवति, शैत्येन समधिकतरं तत् रक्तम् इव उच्छलितं भवति। स्वतनु उपहिताः कण्डिकाः सेवमानाः, तेषां स्कन्धे नैव लम्बिताः कण्डिकाः याः सन्ति, हसन्त्यो याः सन्ति, अङ्गीठी इति यत् कथ्यते तस्य कृते अनेन अयं शब्दः प्रयोजितः। अन्यैः कविभिः कश्मीरदेशवर्णनेषु बिल्लणादिभिः हसन्ति इति तत्र हर्थ इत्यस्य कृते अङ्गीठी इत्यस्य कृते शब्दः प्रायोजि। तो स्वशरीरे एव तान् लम्बयित्वा कण्डिकाः, ते प्रज्वलन्त्यः कण्डिकाः तेषां शरीरेणैव लम्बन्ते, ताः शैत्यं दूरयन्ति, अपहस्तयन्ति। हास्ये हास्यं दधाना, तेषाम् हास्ये तु हास्यं वर्तते, मुखे हास्यं, हृदये वेदना। हास्ये हास्यं दधाना हृदय नयनगाम् आर्तिम् आवेदयन्तो, किन्तु हास्ये तेषां वेदना गुहिता वर्तते। तो हृदय नयनगाम् आर्तिम् आवेदयन्तो, हृदये नयनयोश्च वेदना वर्तते सा ज्ञातुं शक्यते। इदं यद् हास्यं वर्तते तत्तु सुखजन्यं प्रमोदजन्यं हास्यं न वर्तते। वेदनाम् अनुभवन्ति तथापि हसन्ति इति एतादृशानां कश्मीरजनानां वर्णनम् अनेन कृतं। क्वचित् तु विचित्रं वर्णनम् अनेन कृतं। यत् सामान्यैः जनैः न विलोकयितुं शक्यते तत् कविः अवलोकयति। तो रेलयानस्य अवस्थानके कीदृशं दृश्यं वर्तते। यात्रिणां प्रवाहः गच्छति, यानेषु आरोहन्ति यात्रिणः। केचन जनाः अत्यन्तं तटस्थाः निर्लिप्ताः तस्मिन् सम्मर्दे, जनसम्मर्दे, यातायातसम्मर्दे ते स्वकीये एव व्यापारे निमग्नाः सन्ति। ते किमपि नैव चिन्तयन्ति यत् जीवनस्य प्रवाहः क्व याति। एतादृशं वर्णनं रेल्वे अवस्थानकस्य अनेन कृतं। बाष्पप्रेरितयानसीत्कृति चलत् सम्मर्दकोलाहले सामग्री नत भारिका बलिमिलत् सम्भ्रान्तयात्रिव्रजे पार्श्वावस्थितकान्तया प्रमुदितं संलापमा कल्पयन् संक्षोभं कलपूरुपेक्ष्य निरतः सम्मार्जनी बन्धने। बाष्पप्रेरितं यानं यदा अनेन लिखितं तदा बाष्पेञ्जनानि तत्र यानेषु आसन्। इदानीं तु न तथा सन्ति बाष्पयानानि रेलयानेषु। तो बाष्पप्रेरितयान शीतकृति, असौ बाष्पप्रेरितं यानं शीतकृतिं ददाति, उच्चैः शीत्करोति। तस्य ध्वनिः, शीतकृतेः ध्वनिः विस्लिङ्ग् सौण्ड् श्रूयते सम्मर्दकोलाहले। शीतकृतिं यदा ददाति तदा सम्मर्दः कोलाहलश्च
वर्धेते यतो याति याति यानम् इति कृत्वा धावन्ति यातारः। सामग्री न त भारिकावली मिलत् सम्भ्रान्त याति व्रजे। ये भारिकाः सन्ति, कुलीजनाः सन्ति, ते सामग्र्या नताः सन्ति, क्वचित् शीर्षे क्वचित् स्कन्धयोर्वा ते परिच्छदं तत्र निलम्ब्य यान्ति, तेन अवनताः सन्ति। सामग्री न त भारिकावली मिलत् सम्भ्रान्त यात्री व्रजे। यात्री व्रजः तान् अनुधावति, तेषां पृष्ठतः यात्रिणो गच्छन्ति, एतत् सर्वं प्रचलति। किन्तु अन्यत्र दृश्यं कीदृशं? पार्श्व अवस्थित कान्तया प्रमुदितं संलापमा कल्पयन्। पार्श्वे कान्ता प्रिया अवस्थिता वर्तते, प्रमुदितः असौ संलपति स्वप्रिया सह संक्षोभं खलपुरुपेक्ष्य। अयं यः सम्मार्जकः वर्तते, रेल्वे अवस्थानकस्य यः सम्मार्जकः वर्तते, स्वीपर्, असौ सर्वं संक्षोभम् उपेक्ष्य तस्य कृते किमपि न भवति कुत्रापि, तस्मिन्नेव संक्षोभे असौ अवस्थितः। किन्तु प्रियया स्वैरम् आलपति, नास्ति कापि चिन्ता। निरतः सम्मार्जनी बन्धने, असौ स्वकीयां सम्मार्जनीं बन्धयति, कार्यमपि करोति, प्रियया वार्तामपि करोति। या सम्मार्जनी तस्य वर्तते, किञ्चित् त्रुटिता स्यात् ताम् असौ बन्धयति, प्रियया च निमग्नः वार्तालापेपि असौ वर्तते इति। एतादृशं वर्णनं, कीदृशं जीवनं, जीवनस्य वैचित्र्यं तद् अत्र चित्रितं वर्तते। तत्रैव काव्यं भवति। यत् सामान्यैः जनैः यद् वर्णनं क्रियते, यद् रेल्वे यानं चलति, शीतकृतिं ददाति, यात्रिणः धावन्ति, भारिकाः धावन्ति इति सर्वे लिखन्ति, संस्कृते विरच्यते एतादृशं काव्यं। किन्तु तत् सूक्ष्मतया अन्यत्र क्वचित् उपेक्षितम्, अन्यैः न दृष्टं यद् दृश्यं वर्तते, तत्रैव काव्यं। यदस्मिन् जीवनप्रवाहे एकम् इदमपि दर्शनं, तत्र तेन तत्र साम्यं वैषम्यं च स्थापयति, कण्ट्रास्ट् स्थापयति कविः। यद् एकतः जीवनस्य प्रवाहः एतादृशः, अपरतश्च जीवनम् एतादृशमपि तत्रैव प्रचलत्येव इति दार्शनिकधिया निरूपणं क्वचित्। बहूनि काव्यानि अत्यन्तमेव गूढ व्यङ्ग्यार्थसमन्वितानि अस्य गोविन्दचन्द्रपाण्डेयस्य सन्ति। गन्धशीर्षकेण बहूनि काव्यानि अस्मिन् भागीरथी-सङ्कलने तस्य वर्तन्ते। तत्र सूक्ष्मम् अत्यन्तमेव निगूढं दार्शनिकं तत्त्वं वरीवर्ते। एकमेव श्लोकद्वयमेव तत्र पठामि। यद्यपि बहूनि काव्यानि गन्धशीर्षकेण, गन्धकविः अयं वर्तते, किञ्चित् तस्य अभिज्ञानं गन्ध एव चिह्नं वा इति तस्य वर्तते। शून्ये क्वचित् जीर्णग्रहे व्यलोकि समुद्गके गन्धविधानिकैका व्यतीतकालासितचूर्णवास्य कोशे वस्त्रेषु समुज्झितेव। कोशे वस्त्रेषु समुज्झिता क्वचित् शीशिका, गन्धशीशिका, सेंट कुतपं, लघुकुतकं कुतपं गन्धद्रव्यस्य, इत्र इत्यस्य, सेंट इत्यस्य मया कस्मिंश्चित् जीर्णे ग्रहे, उज्झितं गृहं वर्तते, तत्र ये निवासं कुर्वन्ति स्म ते कदाचित् गताः, गृहं तु शून्यं, भग्नावशेष मात्र रूपं वर्तते। अहं तत्र गतवान्, तस्मिन् जीर्णे ग्रहे, उज्जिते ग्रहे, एबंडेंट हाउस मध्ये अहं गतवान्। समुद्गके, कस्मिंश्चित् समुद्गके पिटार्यां, तत्र मया एका शीशिका, तत्र गन्धविधानिका मया दृष्टा। कोशे वस्त्रेषु सा गुहिता आसीत्। कोशे वस्त्राणि सुगन्धितानि वासितानि स्युः इति धिया ये तत्र निवसन्ति स्म जनाः, तैः तत्र कोशे वस्त्रेषु निगूह्य स्थापिताः। तो कविः कथयति यदि एतद् दृश्यं दृष्ट्वा अहं चिन्तयामि, कस्याङ्गभूषार्थमियं प्रयुक्ता। सरलः अर्थः वर्तते, कस्य इमानि वस्त्राणि सन्ति, कस्य अङ्गानि भूषयितुम् इमानि वस्त्राणि, इदं च गन्धद्रव्यम् अत्र स्थापितं वर्तते। संरक्षिता केन, कथं वियुक्ता, केन इयं संरक्षिता, कथं च इयं वियुक्ता। इत्थं विचिन्त्यैव भयं मयाप्तम्। एतद् दृष्ट्वा अहं प्रश्नं करोमि स्वात्मना, यत् कस्य कृते एतत् सर्वम् अत्र सज्जितम् आसीत्, कोऽयं गतः विहाय,
सः दिवङ्गतः स्यात्, सहसा गृहं त्यक्त्वा गतः स्यात्, सामग्री निहिता वर्तते, गृहम् उज्जितं जीर्णं जातं, सः न वर्तते। तो एतत् सर्वं दृष्ट्वा विचार्य च अहं भयग्रस्तः सञ्जातः। यथा अयं गतः स्वकीयं चिह्नम् अत्र स्थापयित्वा तथैव यास्यामि विमुच्य चिह्नम्, अहमपि स्वकीयं चिह्नम् अत्रैव त्यक्त्वा कदाचित् यास्यामि इत्यसौ। सा शीर्षिका तत् कुतपं तत्र उज्जितं, एतादृशीम् अनुभूतिं तत्र जागरयति कविमानसे। बहूनि काव्यानि अस्य सन्ति, समयस्तु तथा न वर्तते, अतएव परिहाय मध्ये मध्ये जगन्नाथपाठकेन आर्या 50 अथवा आर्या 25 इति काव्यं गोविन्दचन्द्रपाण्डेयस्य प्रशस्तौ लिखितम्। प्रशस्ति काव्यान्यपि आधुनिकैरेव कविभिः ये ज्येष्ठा श्रेष्ठा वरिष्ठा कवयः सन्ति तान् अधिकृत्य यादृशानि काव्यानि मार्मिकानि लिखितानि तान्यपि निधयः सन्ति, अस्माकं निधिभूतानि सन्ति। तो जगन्नाथपाठकेन या गोविन्दचन्द्रपाण्डेयस्य प्रशस्तिः गुम्फिता, अत्यन्तं मार्मिकी प्रशस्तिर्वर्तते। कवेः कीदृशी छविः वर्तते, कवेः किं स्वरूपं, पाण्डेयवर्यस्य कवित्वं किम् इति तत्र तेन काव्यभाषयैव परिभाषितं। ततोपि आर्याद्वयमेव पठामि, अर्थं न तथा वितनोमि। भागीरथीरथाग्रे सततमुत्कम्पिता सुवर्णमयी, गोविन्द चन्द्रकीर्ति कापि पताका समुल्लसति। एष उमर खय्यामो रूमी वा हाफिजो वा, एष उमर खय्यामो रूमी वा हाफिजोऽथवा जामी, गालिब इत्याख्यो वासुकी कविर् गोविन्दचन्द्रोऽसौ। अयमपि मार्मिकः कविः वर्तते जगन्नाथपाठकः। तेन आरभ्य भाषायाः कवीनाम् अध्ययनं कृतं। पार्सीकभाषया या कविता महाकवीनां वर्तते तया असौ परिचितो वर्तते। गोविन्दचन्द्रपाण्डेयस्य काव्येष्वपि असौ पार्सीकभाषायाः काव्यपरम्परां परिचिनोति, विलोकयति। अतएव अयं किम् उमर खय्यामो वा स्यात्, रूमी तु महान् कविः वर्तते। पार्सीकभाषायाः हाफिजोपि महाकविः वर्तते पार्सीकभाषायाः, तथैव जामी अपि। तो अयम् उमर खय्यामो वा स्यात्, रूमी वा स्यात्, हाफिजो वा स्यात्, जामी वा स्यात्, गालिबो वा स्यात् इति संशयालङ्कारेण असौ प्रश्नयति। काश्चन अन्याः रचनाः परामृश्यन्ते। प्रभाशङ्कर जोशी अत्यन्तमेव वृद्धः कविः, अस्मिन् शतके असौ आसीत्। प्रज्ञाचक्षुः प्रभाशङ्कर जोशी। 90-द्विसहस्रतमे वर्षे तस्य महाकाव्यं प्रकाशितं भीमायनं। तत्र बाबासाहेब भीमराव अम्बेडकर महोदयस्य जीवनवृत्तं सर्वमपि जीवनवृत्तं प्रामाणिकतया अत्यन्तं ललितबन्धैः पद्यैः तत्र तेन उपस्थापितं। काव्यसमृद्धिर्वर्तते, ऐतिहासिकी दृष्टिर्वर्तते, प्रामाणिकतापि वर्तते इति महाकाव्यम् अस्य उल्लेखनीयं वर्तते। परमानंद शास्त्री संवेदनशीलः कविः वर्तते और नानाविधासु विपुलं लेखनं तस्य वर्तते। सघना अनुभूतयः तस्य काव्ये विश्रान्ताः सन्ति। विरला तदीया विदग्धता वर्तते। का वैदग्धी, का चातुरी, सूक्ष्मं संवेदनम् और भाषायाः तत्र अधिकारः, कालस्य गतिः, कालगतेरवबोधः, स्वसमयस्य अवबोधः इत्यपि महद्वैशिष्ट्यं तदीयकाव्यस्य। 1900-द्विसहस्रतमे वर्षे तस्य मन्थनम् इति काव्यं, खण्डकाव्यं प्रकाशितं। कालिदासीयां शकुन्तलां विषयीकृत्य आधुनिकभावबोधसमन्वितं नवयुगस्य नारी मनोविज्ञानम् आश्रित्य नवीनं काव्यमेतद् वर्तते। अनन्तरं
कार्यं कदाचित् तेन विंशशतके एव कृतं स्यात्, किन्तु एकविंशशतके मरणोत्तरं काव्यं प्रकाशितं। तदीयम् आनन्दगालिबीयम् इति महाकवयः गालिबस्य समग्रस्यापि दीवान् ग्रन्थस्य अत्यन्तमेव श्रमेण सरसतया रसिकतया च कृतः अनुवादः। तस्य कीदृशी गतिर्वर्तते पारसीकभाषायाः मर्मावगाहने इति अस्माभिः ज्ञातुं शक्यते अस्य काव्यस्य पाठेन। रामकरणशर्माणः अत्यन्तमेव सम्माननीयाः महाकवयः सन्ति। तैरपि महाकाव्यं तु न लिखितम्, उपन्यासद्वयी गद्यकाव्यद्वयी वा तेषां वर्तते। रयिषः सीमा च इति तत्तु उपन्यासद्वयं विंशशतके प्रकाशितं, किन्तु बहूनि काव्यसङ्कलनानि तेषाम् एकविंशशतके प्रकाशितानि। ते अनवरतं साहित्यसाधनाम् अकुर्वन्। तेषामपि बहूनि काव्यानि अत्यन्तमेव हृद्यानि मार्मिकानि काव्यानि अस्मिन् शतके अस्माकं काले प्रकाशितानि। 1820 वर्षे सुधर्मा इति काव्यसङ्कलनं तेषां प्रकाशितं। तत्र कीदृशः साहसः वर्तते। तत्र तन्दूरानले स्वकीयां पत्नीं निक्षिपतः युवनेतुः विषये कविता वर्तते। तंदूर मध्ये ओवन मध्ये अग्निर्ज्वलति, तस्मिन्नेव स्वकीयां पत्नीं निचिक्षेप कश्चन युवनेता। सः निगृहीतः कारागारे गतः इति तु, किन्तु तस्य निर्घृणतां तस्य पिशाचताम् अधिकृत्य मार्मिकं काव्यम् अस्मिन् सङ्कलने वर्तते। निठारीकाण्डः सञ्जातः। तत्र बालकान् प्रति कीदृशः अतिचारः कृतः निर्घणैः दुरात्मभिः मनुष्यपिशाचैः अथवा केनचित् मनुष्यपिशाचेन, तदधिकृत्यापि अनेन कविता लिखिता। एतादृशी समकालिकतायाः बोधः अस्य काव्ये लसति, श्लिष्यति वा। एकं श्लोकं तस्य पठामि। व्याधो यत्र निहन्ता क्रौञ्चवधूश्च परिदेविनी साध्वी क्रान्तप्रज्ञहृदये कर्णोद्रेकः स्वयं स्फुरति इति आर्या वर्तते। आर्या सम्राट् असौ वर्तते। व्याधः निहन्ता वर्तते, क्रौञ्चवधू चीत्करोति, क्रौञ्चः निहतः। एतद् अत्यन्तमेव कारुणिकं दारुणं च दर्शम् आदिकवेः हृदयात् आदिकवेर्मुखात् काव्यं स्फुरितं। किन्तु इदं तस्मिन् समये जातम्, इदानीं तन्न भवति। इदानीं किं भवति? क्रौञ्च मिथुनमेव यतः जिघांसु सततं परस्परं द्वेष्टि, तत्र कविः किं कवयेन् मूर्धानं वा स्वयं हन्यात्। अयम् आधुनिकः बोधः वर्तते। ईदृशी विभीषिका, ईदृशी विषमता, विसङ्गतिः इयं वर्तते। असङ्गतिः अलङ्कारः अस्मत् आलङ्कारिकैः प्रतिपादितः। विरोधः, असङ्गतिः, एते द्वन्द्वमूलकाः ये अलङ्काराः सन्ति ते आधुनिककाव्यस्य अलङ्काराः सन्ति। आधुनिककाव्यं तैः महज्जायते, परिपुष्यते। यत्र क्वचित् व्याधः निहन्ता आसीत्, क्रौञ्चवधू परिदेवनं कृतवती, क्रौञ्चः निहतः, तत्र कवेः मुखात् काव्यं स्फुरितं, तस्मिन् काले जातं। क्रौञ्चमिथुनमेव यतः जिघांसु, क्रौञ्चमिथुनमेव परस्परं जिघांसु, इदानीं परस्परं सततं द्वेष्टि। तत्र कविः किं कवयेत्? कविः कथं कवितां तत्र कुर्यात्? कथं कविता निस्सरेत्? यदा यत् क्रौञ्चयुगलं तदानीम् आसीत्, तद् इदानीं परस्परमेव कलहायते। स्वकीयं मूर्धानमेव कवि हन्याद्वा कवयेद्वा इति असौ प्रश्नम् उट्टङ्कयति। एतादृश आधुनिकभावबोधः अस्य काव्ये वर्तते, किन्तु पारम्परिकी प्रज्ञा, यथा मया उक्तं यद् एते ये महान्तः कवयः सन्ति, अत्यन्तमेव ज्येष्ठाः वरिष्ठाः वर्षीयान्सः कवयः सन्ति। 80 वर्षप्रायाः 90 वर्षप्रायाः एते कवयः अस्माकं मध्ये विराजन्त इति अस्माकं सौभाग्यम्। एतेषां काव्ये अस्माकम् अनुचानानाम्, अस्माकं ऋषीणां या प्रज्ञा वर्तते सा तु सङ्क्रान्तैव
किन्तु यस्मिन् काले ते वस्तुतः जीवन्ति तत् कालं तु न ते उपेक्षन्ते इत्यपि अस्माभिः चिन्तनीयम्। सत्यव्रतशास्त्री महाकवि वर्तते, तेन बहु लिखितं वर्तते, बहु तेन अर्जितं वर्तते। तस्य अत्यन्तमेव मम प्रियः ग्रन्थः वर्तते दिने दिने याति मदीय जीवितम्। इयं दैनन्दिनी वर्तते, इयं दुर्लभा विधा वर्तते संस्कृते, स्वल्पा एव दैनन्दिनीं गुम्फन्ति। मयापि दैनन्दिनी स्वकीया क्वचित् प्रकाशिता वर्तते, किन्तु सा अत्यन्तमेव लघुकाया वर्तते। अयं तु महाग्रन्थः 1919 वर्षे सत्यव्रतशास्त्रिणः प्रकाशितः। गद्यं तस्य अत्यन्तमेव हृद्यं, शब्दसौष्ठवं, व्याकरणसम्मताः अत्यन्तमेव परिष्कृताः प्रयोगाः यथा अनेन विधीयन्ते, तेन ये नवयुवानः सन्ति ते शिक्षयन्तु यद् शोभनं गद्यं कथं लेखनीयं। बाणभट्टवद् गद्यम् इदानीं नापेक्ष्यते, दण्डिवद् गद्यम् इदानीं तथा नापेक्ष्यते, शिवराजविजयसदृशमपि गद्यम् इदानीम् अतीतकालस्य तद् गद्यं जातं, किन्तु परिष्कृतं स्यात्, प्रौढं गद्यं स्यात्। बालोचितं गद्यं सदा न स्यात्। बालकानां कृते यदि लिख्यते तर्हि बालोचितं भवतु। केचन तादृशाः गद्यकाराः सन्ति, प्रौढानां कृते साहित्यं लिखन्ति किन्तु गद्यं तत्र बालोचितमेव लिखन्ति। तेषां तादृशी प्रकृतिः सञ्जाता यत् सरलमेव लिखामः। जटिला जीवनस्य स्थितिर्वर्तते, तत्र प्रौढिः अपेक्षते, भाषायामपि क्वचित् प्रौढिः स्यात् इति अपेक्षते। अस्मिन् दैनन्दिनी ग्रन्थे गद्यस्य प्रौढिः कामपि पराकाष्ठाम् आरूढा इति अस्माभिः। संस्मरणानि तु अत्यन्तमेव दुर्लभानि सन्ति। कासु समितिषु अयम् उपस्थितः, कान् जनान् अयं सङ्गतः, किं तेन अवलोकितं। क्वचित् गृहे कलहः सञ्जातः, क्वचित् अन्यथा किञ्चित् जातं, क्वचित् सुखदः क्षणाः सञ्जाताः। नाना अनुभूतयः अनेन वर्णिताः, स्वैरं वर्णिताः, साधु वर्णिताः और निर्द्वन्द्वं च वर्णिताः सन्ति। इयं या निर्भीकता वर्तते संस्कृतसाहित्यकारस्य, सैव इदानीम् अपेक्षते। सर्वत्र नमनं कारं जनाः लिखन्ति अस्मिन् अस्माकं काले। सर्वत्र ते औपचारिकं किमपि कुर्वन्ति, ते अनौपचारिकं ते नैव कुर्वन्ति। स्वकीयानि आवरणानि ते नैव मोचयन्ति। हृदयग्रन्थयः तैः नैव त्यज्यन्ते इति क्वचित् दृश्यते। रचनाकारस्तु कविस्तु स एव महान् भवति यः हृदयग्रन्थिः जहाति, निरावरणतां याति, तदानीमेव महाकविः स्यात्। तो अस्माकं साहित्ये, आधुनिके साहित्ये, अन्यासु भाषासु यत् साहित्यं लिख्यते तस्य एतद् वैशिष्ट्यं, वैलक्षण्यं यद् सर्वाणि आवरणानि अपाकृत्य रचनाकाराः सर्जनां कुर्वन्ति। क्वचित् संस्कृतस्य ये रचनाकाराः सन्ति ते आवरणानन्तरम् आवरणं पुनः धारयन्ति, अनन्तरं चित्ते कवयन्ति, मुग्धाः भवन्ति, स्वकीयं काव्यं स्वयमेव तत्र ते आस्वदन्ते इत्यपि भवति। ये कवयः तत्र महान्तः सन्ति तेषां विषये मया उच्यते, ते तु तथा न सन्ति। जगन्नाथपाठकोऽपि तथैव मनीषी कविः वर्तते। तस्य प्रायशः सर्वमपि साहित्यं विंशे शतके प्रकाशितं, किन्तु 3उत्तर-2000 वर्षे 2003 वर्षे वा तस्य गालिब काव्यं प्रकाशितम् एकविंश शतके। इदमपि अतिमहदवदानं तस्य वर्तते। गालिब काव्यानाम् अनुवादः, तस्य सुदीर्घाया जीवनसाधना वर्तते। तस्य पर्शियन् भाषायाः, पार्सिक भाषायाः तदीय काव्यस्य या अवगतिः तस्य वर्तते जगन्नाथपाठकस्य। सा अत्र रचनात्मकं स्वरूपम् आधाय अभिव्यक्तिपाटवेन तत्र संगच्छते। दीवाने गालिब इति ग्रन्थस्य अयम् अत्यन्तमेव मनोहारी सरसा अनुवादः वर्तते। समच्छन्दसि गालिब काव्यं तेन अवतारितम् इति दुर्लभः कश्चन अयं प्रयासः वर्तते। अनन्तरं च 1919 वर्षे जगन्नाथसुभाषितम् इति सुभाषितानाम् आर्याणां वा सङ्कलनं
अनन्तरं च पुनरपि एकं सङ्कलनं तस्य प्रकाशितं। बहु साहित्यं, प्रचुरं साहित्यं तस्य इदानीमपि अप्रकाशितं तिष्ठति। ये तस्य सहचराः सन्ति, वनमाली विश्वालप्रभृतयः, ते तदीयानि अवशिष्टानि काव्यानि प्रकाशयन्ति इति तु हर्षस्य अवसरः वर्तते। एतत् काव्यं इदं सङ्कलनं तस्य प्रकाशितं। कीदृशी तदीया कविता वर्तते, दुर्लभा कविता वर्तते। अयमपि तादृशः कविः वर्तते यस्य उदाहरणं प्रायशः अन्यः न स्यात्। यथा गोविन्दचन्द्रपाण्डेयः वर्तते, सः तादृशः कविः यस्य तुलनाम् अन्यः कदाचित् नारोहेत। अयमपि जगन्नाथपाठकोऽपि तादृशः कविः वर्तते यद् अस्य कोटिम्, अस्य तुलां वा प्रायशः अन्यः न आरोहेत। ये युवकवयः सन्ति तेषु हर्षदेव माधवः, शतावधानी गणेशः, बलरामशुक्लः, एतेपि युवानः सन्ति, किन्तु एते अत्यन्तमेव प्रौढाः, विचक्षणाः, विलक्षणाः कवयः सन्ति। एतेषामपि काव्यं तादृशं यत् अनुकरणं तस्य कर्तुं न शक्यते। यदि अन्ये अनुकरणं कुर्युः तर्हि ते हास्यास्पदं क्वचित् भवेयुः। एते तादृशाः कवयः सन्ति। एते स्वकीयस्य उदाहरणं स्वयमेव सन्ति, यथा जगन्नाथपाठकः। तस्य आर्यां पठामि। इमपि तस्मात् एकविंशशतके प्रकाशितात् काव्यसङ्कलनात् वर्तते। त्वद्वार्ताहर आयात् वातस्त्वद्गन्ध माहरेदपि वा, वातायनी मदीया तिष्ठत्युद्घाटिता सततं। मदीया वातायनी सततमेव उद्घाटिता वर्तते। मदीयः यः गवाक्षः वर्तते, वातायनी या वर्तते, झरोखा इत्यस्य कृते शब्दः अनेन निर्मितः, वातायनी। तो मदीया वातायनी सदैव निरन्तरम् अनवरतम् उद्घाटिता वर्तते। क्वचित् त्वदीयः वार्ताहरः आगच्छेत्, तव सन्देशहरः क्वचित् आगच्छेत्, अथवा वात एव त्वदीयं गन्धम् आहरेत् इति धिया इयं वातायनी मया न पिहिता इत्येव केवलं कथयति। अत्र प्रणयभावना वर्तते, रहस्यदर्शनं वर्तते, प्रतीक्षायाः चिरन्तनभावः वर्तते, रहस्यबोधोऽपि वर्तते। एतत् सर्वं जगन्नाथपाठकस्य काव्येषु निहितं वर्तते। कापिशायिन्याः काव्यानि वा स्युः, मदिराविषयकानि काव्यानि वा स्युः, सर्वत्र एतादृशाः भावाः, रहस्यबोधभावाः, जीवनस्य रहस्योन्मीलनपराः भावाः तत्र सन्ति। रेवाप्रसाद द्विवेदीवर्यः अस्माकं प्रौढतमेषु कविषु अग्रगण्यः वर्तते। तस्य स्वातन्त्र्यसम्भवं कुमारविजयम् इति द्वे महाकाव्ये अस्मिन् शतके प्रकाशिते। एतद् महाकाव्यं स्वातन्त्र्यसम्भवं विशिष्य अधिकृत्य पुष्कला चर्चा सञ्जाता। अप्रतिमं महाकाव्यं वर्तते। 80 सर्गात्मकं जातमासीत्, ततोपि अधिकतरं सर्गाः क्वचित् वर्तन्ते। तेन समग्रस्य भारतस्य आवैदिककालात् प्रागैतिहासिककालात् अद्यावधि अस्मिन् कालं यावत् समग्रापि ऐतिहासिकी राजनैतिकी परिस्थितिः स्वैरं निर्भीकतया चित्रिता। यादृशी तस्य अभिव्यक्तिः आसीत्। प्रगल्भते असौ, सर्वत्र प्रगल्भः वर्तते। क्वचिदपि सत्यकथने नैव संकुचति तदीयं कविमानसम् इति। परिष्कारस्तु अत्यन्तमेव दुर्लभः वर्तते। अस्मिन्नेव शतके तस्य बहूनि मुक्तककाव्यसङ्कलनान्यपि प्रकाशितानि। तत्र मननशीलः यः कविः वर्तते रेवाप्रसादः, तस्य स्वरूपं मतान्तरम् इति काव्ये एकोत्तर-द्विसहस्रतमे वर्षे प्रकाशिते काव्ये तस्य इदं स्वरूपम् उपलक्ष्यते। सुगतो ब्रवीति इति काव्ये 2000-2001 वर्षे, एकवर्षानन्तरमेव अपरं काव्यसङ्कलनं प्रकाशितम्। अफगानिस्तान मध्ये बामियान मूर्तयः ये ध्वस्ताः आतङ्ककारिभिः नरपिशाचैः, तद्घटनाम् अधिकृत्य मार्मिकी प्रतिक्रिया अस्मिन् काव्ये वर्तते। एवमेव अमेरिका 2008 वर्षे
काव्यसङ्कलनं तदीयं प्रकाशितं। तत्र 3 दीर्घाणि खण्डकाव्यानि सन्ति। अमेरिकां गत्वा तत्र यादृशं जीवनम् अवलोकितं तत्सर्वम् अत्र काव्यफलके विस्तीर्णे काव्यफलके अनेन चित्रितं। 46 अत्र छन्दांसि सन्ति। लास् एञ्जल्स्, वाशिङ्ग्टन्, बोस्टन् इत्यादि नगराणि, अमेरिकायाः वनानि, अरण्यानि, विश्वविद्यालयाः वा तेन यथा दृष्टाः शब्दचित्रेषु तेन अंकिताः। भाविकः अलङ्कारः अत्र वर्तते। तद् भाविकमिति प्राहुः प्रबन्धविषयं गुणं प्रत्यक्षा इव दृश्यन्ते यत्र अर्थाः भूतभाविनः। यत्र कविदृष्टा अर्थाः प्रत्यक्षायमाणाः चक्षुस्समक्षम् आविर्भवन्ति तत्र भाविकः अलङ्कारः स्यात्। तो सर्वत्र अस्मिन् काव्ये भाविकः अलङ्कारः वर्तते। एतत्तु याचामहे इति 55 छन्दस्सु कविता अस्मिन्नेव सङ्कलने वर्तते। समकालिकजीवने याः विसङ्गतयः सन्ति ताः विसङ्गतिः प्रति कटाक्षपातः अत्र विहितः वर्तते। कटाक्षितास्ताः विसङ्गतिः विधेर्होमो निषेधा नले इति कविता। तो संस्कृतकविः किं करोति? घटना सञ्जाता 11 दिनाङ्के सितम्बर मासस्य 1920 वर्षे न्यूयार्क नगरे वर्ल्ड ट्रेड सेण्टरोपरि आतङ्कवादिभिः बम् विस्फोटेन सर्वाणि भवनानि तानि भवनपरिसरः असौ ध्वस्तः। तां घटनाम् अधिकृत्य इयं कविता तेन मार्मिकी कविता तेन प्रणीता वर्तते। एवमेव रामपरिसङ्ख्या तत्र तस्मिन्नेव वर्षे 1928 वर्षे रेवाप्रसाद द्विवेदीवर्याणां प्रकाशिता। तत्र 21 छन्दस्सु दार्शनिकावबोधपुरस्सरं तात्विकधिया तत्र यत् बावरी मस्जिद घटना सञ्जाता तस्या घटनायाः पृष्ठभूमौ रामस्य किं स्वरूपम् इति दार्शनिकदृष्ट्या कविः उट्टङ्कयति, कविः उत्कीर्णं करोति। यद् वास्तविकः रामस्तु अयं वर्तते। यः रामः एवं तत्र पूज्यते, इयं तत्र जन्मभूमिः तस्य इति यत् किमपि कथ्यते सः रामः अन्यः स्यात्। रामः वास्तविकः, वास्तविकता रामस्य इयं वर्तते इति। अस्मि अहमेव इति 200 छन्दस्सु अस्य महाकवेः चिन्तनप्रवणम् आत्मावलोकनपरिपूर्णं काव्यं वर्तते। अयि शकुन्तले इति काव्यं तस्य वर्तते। 24 छन्दस्सु वर्तते। कालिदासस्य शकुन्तलाम् अधिकृत्य पुनः पुनः अनुसन्धानं कृतं भावनात्मकं तत्र तादात्म्यं कालिदासीया शकुन्तलया अनेन तत्र स्थापितम्। अयि नीलनदी इति 1900 वर्षे तस्य कवितापुस्तकं प्रकाशितं। नीलनदीम् अधिकृत्य सभ्यता विमर्शः कश्चन अनेन तत्र विहितः। समग्रायाः मिडिल ईस्ट सभ्यतायाः, एशियायाः सभ्यतायाः वा अनेन तत्र विहगावलोकनं नीलनदी प्रवाहं तत्र ध्यायता कृतम्। रामजी ठाकुरः मार्मिकः कविः वर्तते। प्रायशः उपेक्षितः अज्ञातपूर्वः कविः वर्तते। साहित्य अकादमी पुरस्कारः तेन लब्धः इति तु सौभाग्यमेव अस्माकं सर्वेषां। तेन किञ्चित् अभिज्ञानं तस्य सम्प्रति जातं। प्रेमरहस्यम् इति 2002 वर्षे प्रकाशितं तस्य खण्डकाव्यं 50 शार्दूलविक्रीडितछन्दस्सु वर्तते। तत्र पर्यावरणं दूषितम् उपभोक्तृवादेन कथं प्रकृतिः निगीर्यते, कथं निसर्गसम्पत् निगीर्यते, स्वार्थलिप्सा मानवानां कथं पर्वतान् खादति, अरण्यानि वनानि भक्षयति इति अत्यन्तमेव कारुणिकधिया तेन अत्र प्रकटीकृतं। तत्र निर्वनीक्रियते धरित्री इति कवेः पीडा वर्तते। वृक्षस्य मनुष्याणां च कीदृशः अन्तरङ्गसम्बन्धः। तत्र वृक्षाः सजीवाः जायन्ते, ते वार्तां कुर्वन्ति, ते पात्राणि भवन्ति काव्ये इति साक्षात् अनुभवः कवेः वर्तते। इति एतादृशः संवेदनमयः कविः अयं वर्तते। 25 वर्षे अस्यैव कवेः गोविन्दचरितामृतम् इति काव्यं प्रकाशितम्।
चरितकाव्यं वर्तते। गोविन्दठक्कुर यः काव्यप्रकाशटीकाकारः वर्तते, स मिथिलायां प्रादुर्भूतः षोडशे शतके। दशसु सर्गेषु तस्य जीवनचरितं, समग्रं जीवनचरितम्। इदमपि दुर्लभं वैशिष्ट्यम् अस्य रामजी ठक्कुरस्य, यत् उपेक्षितः कश्चन आचार्यः तस्य समग्रं जीवनम् अनुसन्धाय महाकाव्यरूपेण अत्र अनेन प्रस्तुतम्। मुक्तककाव्यं तु अत्यन्तं मार्मिकं वर्तते। मुग्धत्वं सर्वत्र वर्तते, मौग्ध्यभावः वर्तते अस्मिन् कवौ। यत् छलं वर्तते, प्रपञ्चाः ये वर्तन्ते आधुनिकजीवनस्य, तानि नैव परिचिनोति अयं। स्वकीये एव मुग्धसंसारे असौ विश्राम्यति। ईश्वरस्य बोधः तत्र वर्तते, तस्यां मुग्धतायां, तस्यां तत्र सौन्दर्यं वर्तते, ईश्वररूपता तत्र राराजते। मामपि पश्य मुरारे, क्षिप्तं पादाहतं च मार्गेऽस्मिन्, मर्दितमपि प्रसूनं पवनसुयोगात् कदापि गच्छेत् त्वाम् इति कथयति। हे मुरारे, हे प्रभो, मामपि पश्य, क्षिप्तं पादाहतं च मार्गेऽस्मिन्, अहं क्षिप्तः मार्गे त्वदीये क्वचित्, पवनसुयोगात् कदापि गच्छेत् त्वां मर्दितमपि प्रसूनं। पादैः निहतस्य मर्दितस्य प्रसूनस्यापि सौरभं सुगन्धिः क्वचित् त्वाम् उपसर्पति इति कृत्वा मय्यपि दृष्टिपातो देयः, दृष्टिपातः कार्यः इति एतादृशी अभिव्यक्तिः अस्य वर्तते। नारीम् अधिकृत्य भव्य आर्याः अत्यन्तमेव रमणीयाः, कारुणिक्यः, आधुनिकभावोदसमन्विताः अस्य वर्तन्ते। विक्रीता धनलोभात् स्वर्गप्रलोभात् क्वचित् प्रदत्ता वा, अवमानितेः नारी सम्प्रति जागर्ति मानमधिगन्तुम्। एतादृशी अभिव्यक्तिः। क्वचित् सरला प्राञ्जला सरसा अभिव्यक्तिर्वर्तते, किन्तु साहसिकः कविः वर्तते तो नार्याः पक्षे आत्मनः स्वरं मेलयति। विक्रीता धनलोभात् स्वर्गप्रलोभात् क्वचित् प्रदत्ता वा, अवमानितेः नारी सम्प्रति जागर्ति मानमधिगन्तुम्। धनमिव मता सदेयं धर्मसुतेनापि हारिता द्यूते, शुरिव हता कदाचित् मुनिना पेशा मानवी क्रूरं। मुनयोऽपि येनां निघ्नन्ति ताडयन्ति, अधुना प्रबोधमाप्ता पश्यत्यात्मानमाहतां नितराम्। अधुना सा जागरिता वर्तते, प्रबोधं प्राप्ता वर्तते। सा आत्मानम् अवलोकयति यत् कीदृशाः अत्याचाराः मयि पुरुषैः विहिताः। लब्धुं निजाधिकारं यतमानेयं न रुद्यतां पन्थाः। इयं सा उत्थिता वर्तते, निजम् अधिकारं लब्धुं यतमानः वर्तते, अस्य पन्थाः नैव रोद्धव्यः। कल्पलतेव सदेयं स्नेहरसेनैव सिच्यतां साधु, अर्धांगिनी प्रसिद्धा सर्वस्वं या मुदा प्रयच्छन्ति इति। एतादृशानि काव्यानि अनेन प्रणीतानि। हर्षदेव माधवस्य बहूनि काव्यानि अस्मिन् शतके प्रकाशितानि। अन्येपि ये कवयः सन्ति। बलराम शुक्लः वा स्यात्, शतावधानी आर् गणेशः स्यात्, प्रवीणः पण्ड्या वर्तते, कौशल तिवारी वर्तते, युवानः कवयः बहवः सन्ति। एतेषु प्रौढः कविः वर्तते विन्ध्येश्वरी प्रसाद मिश्रः। तस्य अभिव्यक्तिस्तु परिष्कृता वर्तते, प्रौढिप्रकर्षः तस्य काव्येषु वर्तते। नूतनछन्दसु तेन कविता रचिता। महाराज दीनपाण्डेयः वर्तते, तस्यापि अन्यादृशी एव अभिव्यक्तिर्वर्तते। तस्य मौनवेदः 19 ऊनविंशशततमे वर्षे 20 शतके प्रकाशितः। अनन्तरं काक्षेण वीक्षितं बहुकालादनन्तरम् इति संकलनं तस्य प्रकाशितं। 4 वर्षे इदं प्रकाशितं। तस्य अभिव्यक्तिः पारसीक भाषया या कविता परंपरा वर्तते ताम् अनुधावति। नवीनं तस्य काव्यं 17 वर्षे प्रकाशितं। मध्ये यक्षमेघयोः। अत्र मेघदूतम् अनुसृत्य काचन नवीना अभिव्यक्तिर्विहिता। तत्र छन्दोद्वयी उपात्ता।
एकं तु मन्दाक्रान्तः छन्दः, अपरं च चतुष्पदी रुबाई छन्दः। तो आधुनिक भावबोध कथम संक्राम्यति कवितायां, पारंपरिक छंदसि विरचिता वा स्यात्, आधुनिक छंदसि विरचिता वा स्यात्। तो यह यक्ष मध्ये यक्षमेघयोः इति काव्यस्य यः नायकः यक्षः वर्तते, या वा यक्षिणी वर्तते, ते अस्माकं समयस्य पात्रे सन्ति, अस्माकं समयस्य ते चरित्रे वर्तेते। तो तासां याः अनुभूतयः सन्ति ते मार्मिकतया अत्र गुम्फिताः सन्ति। समयः बहु जातः, सर्वेषाम् एतेषां कवीनां काव्यानि उदाहरणतया वर्तन्ते, किन्तु इदानीं तु कालातिपातः जायते इति धिया अत्रैव विरमामि। कदाचित् क्वचित् अन्यस्मिन् अवसरे अवशिष्टाः ये कवयः, अन्यच्च ये गद्यकाराः सन्ति, तान् अधिकृत्य चर्चां करिष्ये। नमो नमः, धन्यवादाः।